विचयी सुवर्णबिन्दु रक्षोभ्य सर्वभागीश्वरेश्वरः महाप्रदो महागणो महाभूतो महानिधिः कुन्दरकुन्दरपर्जन्यपावनोनिलः अमृतांशो मृतवपो सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् चतुर्तापनः ज्ञाननिशोधनः सहस्राक्षी सप्तजिह्वा सप्तैगा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृभयनाशनः अनुबृहत्कृशस्थूलो गुणबृहन्निर्गुणो महान् अधृतः स्वधृतः भारहृत्करितो योगी योगीश सर्वकामदः आश्रमश्रमणक्षाम सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितामः अपराजितः सर्वसहो नियन्ता नियोनयः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रिया घोषय प्रियवर्तनः विहाय सगति ज्योतिषीर्षचतुर्भुः रविविलोचनः सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकतो प्रियः अनिर्भिन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनः स्वस्ति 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 दक्षिणः